श्रीकेशवाय नमः। श्रीनारायणाय नमः। श्रीमाधवाय नमः। श्रीगोविन्दाय नमः। श्रीविष्णवे नमः। श्रीमधुसूदनाय नमः। श्रीत्रिविक्रमाय नमः। श्रीवामनाय नमः। श्रीश्रीधराय नमः। श्रीऋषिकेशाय नमः। श्रीपद्मनाभाय नमः। श्रीदामोदराय नमः। श्रीसङ्कर्षणाय नमः। श्रीवासुदेवाय नमः। श्रीप्रद्युम्नाय नमः। श्री अनिरुद्धाय नमः। श्रीपुरुषोत्तमाय नमः। श्री अधोक्षजाय नमः। श्री नरसिंहाय नमः। श्री अच्युताय नमः। श्री जनार्दनाय नमः। श्री उपेन्द्राय नमः। श्री हरये नमः। श्री कृष्णाय नमः। इति श्रीकृष्णचतुर्विंशतिनामावलिः सम्पूर्णः।